ॐ नमो नारायणाय। श्री नरसिंह स्तोत्रम्। प्रह्लादः नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमस्ते वासुदेवाय नमस्ते करुणाकर नमस्ते विश्वरूपाय नमस्ते सर्वमूर्तये नमो ब्रह्मण्य देवाय को ब्राह्मणहिताय स जगत्हिताय कृष्णाय गोविन्दाय नमो नमः। ब्रह्मत्वे सृजते विश्वं स्थितौ बालयति पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये। देवा यक्ष सुरा सिद्धा नागा गन्धर्व किन्नरा पिशाचा राक्षसासैव मनुष्या बसवस्तथा भक्षिणस्तावराच्चैव पिपीलिकसरीसृपा भूम्या भोग्निर्नभो वायुः सप्तस्पर्शस्तथा रसः। रूपं कन्तो मनोबुद्धि आत्मा कालस्तथा गुणा एतेषां परमार्थ सर्वमेतत्त्वमच्युत। विद्या विद्ये भवान् सत्यम् असत्यं द्वं विषां ऋते प्रवृत्तं स निवृत्तं सकर्म भेदोदितं भवान्। समस्तकर्म भोक्ता च कर्मो भगराणिनि सा त्वमेव विष्णो सर्वाणि सर्वकर्म बलं च मय्यं यत्र तदाशेषभूतेषु भुवनेषु स तदैव व्याप्तिरैश्वर्यगुणसं सुसिखे प्रभो। द्वां योगिनश्चिन्तयन्ति द्वां यजयन्ति स याजग हव्यकव्यभुगे कस्त्वं पितृदेव स्वरूपतृत्। रूपं महत्ते स्थितमत्र विश्वं तदस्य सूक्ष्मं जगदेततीस रूपाणि सूक्ष्माणि स भूतभेदा देष्वन्तरात्माख्यमतीव सूक्ष्मम्। तस्माच्च सूक्ष्मादिविशेषणानाम् अगोचरे यत्परमात्मरूपम् किमप्यचिन्त्यं तव रूपस्मति तस्मै नमस्ते पुरुषोत्तमाय। सर्वभूतेषु सर्वात्मन्या शक्तिरपराधव गुणाश्रया नमस्तस्यै शाश्वतायै सुरेश्वरा। यातीतगोचरा वासां मनसां सा विशेषणा ज्ञाननिज्ञानपरिच्छेद्या तां वन्दे सैश्वरीं पराम्। ॐ नमो वासुदेवाय तस्मै भगवते च व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽखिलस्य नमस्तस्मै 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 महात्मने। नामरूपं न यस्यास्ति योऽस्ति वेनो बलभ्यते योऽन्ततिष्ठन्न शेषस्य पश्यति सः। शुभाशुभं तं सर्वसाक्षिणं विष्णुं नमस्ते परमेश्वरम्। नमोऽस्तु विष्णवे तस्मै अस्य भिन्नमिदं जगत् तेस्य जगदामात्य स प्रसीदतु मे व्ययः। युत्रोदमेदप्रोदं स विश्वमक्षरञ्चन्यगे आधारभूत सर्वस्य स प्रसीदतु मे हरिः। ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः। यत्र सर्वं यद सर्वं य सर्वं संश्रयः सर्वगत्वा धनन्दस्य स एवाहमवस्थितः। मत्तः सर्वमहं सर्वं मयि सर्वं सनातने। अहमेवाश्यो नित्यपरमात्मात्मसंश्रयः ब्रह्मसज्योऽहमेवाग्रे तदान्ते स परः पुमान्। इति श्रीनरसिंहसहस्रं सम्पूर्णम्। ॐ नमो नारायणाय।